त्रयोदशः सर्गः दशरथविलापः। अतदर्हं महाराजं शयानमथथोचितं ययातिमिव पुण्यान्ते देवलोकात् परिच्युतम् अनर्थरूपा सिद्धार्थाख्यभीता भयदर्शिनी पुनराकारयामास तमेव वरमङ्गना। त्वं कथसे महाराज सत्यवादी दृढव्रतः मम चेमं वरं कस्माद् विधारयितुमिच्छसि। एवमुक्तस्तु कैकेय्या राजा दशरथस्तदा प्रत्युवाच ततः क्रुद्धो मुहूर्तं विह्वलन्निव मृते मयि गते रामे वनं मनुजपुङ्गवे हन्ता नार्ये ममामित्रे सकामा भव कैकेयी स्वर्गोऽपि खलु रामस्य कुशलं दैवतैरहं प्रत्यादेशादपि हितं धारयिष्ये कथं बत। कैकेय्याः प्रियकामेन रामः प्रव्राजितो वनं यदि सत्यं ब्रवीम्येत् तदसत्यं भविष्यति। अपुत्रेण मया पुत्रश्रमेण महता महान् रामो लब्धो महाबाहुः स कथं त्यज्यते मया। शूरश्च गतविद्यश्च जितक्रोधः क्षमापरः कथं कमलपत्राक्षो मया रामो विवास्यते। कथमिन्दीवरश्यामं दीर्घबाहुं महाबलम् अभिराममहं रामं प्रेषयिष्यामि दण्डकान् सुखानामुचितस्यैव दुःखैरनुचितस्य च दुःखं न पश्येयं कथं रामस्य धीमतः। यदि दुःखमनुत्पाद्य मम संक्रमणं भवेत् अदुःखार्हस्य रामस्य ततः सुखमवाप्नुयाम्। नृशंसे पापसंकल्पे रामं सत्यपराक्रमं किं विप्रियेण कैकेयी प्रियं योजयसे मम। अकीर्तिरतुलालोके ध्रुवः परिभवश्च मे तथा विलपतस्तस्य परिभ्रमति चेतसः। अस्तमभ्यागमत्सूर्यो रजनी चाभ्यवर्तत सा त्रियामा तथार्तस्य चन्द्रमण्डलमण्डिता राज्ञो विलपतस्तस्य न व्यभासत शर्वरी तथैवोष्णं विनिश्वस्य वृद्धो दशरथो नृपः। विललापार्तवद्दुःखं गगनासक्तलोचनः न प्रभातं त्वयेच्छामि निशे नक्षत्रभूषणे क्रियतां मे तया भद्रे रचितोऽयं मयाञ्जलिः। अथवा गम्यतां शीघ्रं नाहमिच्छामि निर्घृणां नृशंसां कैकेयीं द्रष्टुं यत्कृते व्यसनं महत्। एवमुक्त्वा ततो राजा कैकेयीं संयताञ्जलिः प्रसादयामास पुनः कैकेयीमिदमब्रवीत् साधुवृत्तस्य दीनस्य त्वत्कतस्य गतायुषः प्रसादः क्रियतां देवी मम राज्ञा विशेषतः। शून्येन खलु शुश्रोणि मयेदं समुदाहृतं कुरु साधुप्रसादं मे बाले सहृदयाख्यसि। प्रसीद देवि रामो मे त्वद्दत्तं राज्यमव्ययं लभतामसि तापाङ्गे यशः परमवाप्स्यसि। मम रामस्य लोकस्य गुरूणां भरतस्य च प्रियमेतत् कुरु श्रोणि कुरु चारुमुखे क्षणे। विशुद्धभावस्य हि दुष्टभावा ताम्रेक्षणस्याश्रुकलस्य राज्ञः श्रुत्वा विचित्रं करुणं विलापं भर्तृनृशंसा न चकारवाक्यं ततः स राजा पुनरेव मूर्छितः। प्रियामतुष्टां प्रतिकूलभाषिणीं समीक्ष पुत्रस्य विवासनं प्रति क्षितो विसंज्ञो निपपात दुःखितः। इतीव राज्ञो व्यथितस्य सा निशा जगामघोरं श्वसतो मनस्विनः विबोध्यमानः प्रतिबोधनं तदा निवारयामास स राजसत्तमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे दशरथविलापो नाम त्रयोदशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।